सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कार्ये श्रद्धा। कश्चन धनिकः पूर्वं वसति स्म। एकवारं सः कञ्चित् स्वप्नम् अपश्यत्। स्वप्ने देवी आगत्य मम निमित्तम् एकं मन्दिरं निर्मातु इति उक्त्वा अन्तर्हिता अभवत्। धनिकः प्रातः उत्थाय सङ्कल्पितवान् यत् मया देव्याः आज्ञा अवश्यं पालनीया इति। अतः सः मन्दिरं निर्मातुं स्थलस्य अन्वेषणम् आरब्धवान्। समुचितं स्थलं प्राप्तं तेन अल्पे एव काले। तत्र मन्दिरनिर्माणकार्यम् अपि आरब्धम्। ततः सः देव्याः मूर्तिं निर्मातुम् उत्तमस्य शिल्पिनः अन्वेषणम् आरब्धवान्। देव्याः अनुग्रहेण कश्चन उत्कृष्टः शिल्पी तेन प्राप्तः। धनिकः शिल्पिनं प्रणम्य स्वस्य मनसि देव्याः मूर्तेः यत् स्वरूपम् आसीत् तत् विवृतवान्। तदानुगुण्येन शिल्पी श्रद्धया भक्त्या च मूर्तिनिर्माणकार्यम् आरब्धवान्। मूर्तिनिर्माणकार्यसमापनसमये अनवधानताकारणात् मूर्तेः मुखे लघुः कलङ्कः जातः। तस्य दर्शनात् शिल्पी नितरां खिन्नः। मम समग्रः प्रयासः विफलः जातः इति सः अचिन्तयत्। ततः सः नूतनायाः मूर्तेः निर्माणम् आरब्धवान्। केषाञ्चित् दिनानाम् अनन्तरं धनिकः शिल्पिनः समीपम् आगतवान्। तत्र देव्याः मूर्तिद्वयम् आसीत्। एतत् दृष्ट्वा महत् आश्चर्यं प्राप्नुवन् सः धनिकः शिल्पिनम् अपृच्छत्, महोदय, मया तु एकस्याः एव मूर्तेः निर्माणं सूचितम्। अत्र तु मूर्तिद्वयं दृश्यते। किमर्थं मूर्तिद्वयं निर्मितं भवता इति। तदा शिल्पी अकथयत्, महाशय, प्रथममूर्तेः मुखे एकः लघुः कलङ्कः जातः अनवधानताकारणात्। अतः मया नूतना मूर्तिः निर्मिता इति। तत् श्रुत्वा धनिकः पुनः अवदत्, को वा पश्येत् तं लघुं कलङ्कम्। सूक्ष्मदर्शनात् अपि मया तु कस्याञ्चिदपि मूर्तौ कोऽपि कलङ्कः न लक्षितः एव इति। तदा शिल्पी अवदत्, महाशय, अन्यः पश्यति वा न वा, किन्तु अहं यदा पश्यामि तदा मम मनसि तत् कलङ्कयुतं मुखमेव तिष्ठति, न तु देव्याः प्रसन्नतापूर्णं निष्कलङ्कं मुखम्। मनस्साक्ष्यविरोधिकार्यं कर्तुं न अर्हामि अहम्। अतः एव अपरा मूर्तिः निर्मिता मया। कलङ्करहितायाः देवीमूर्तेः प्रतिष्ठापनं जातं चेदेव मम तृप्तिः भवेत्, न अन्यथा। धनिकः तस्य विशिष्टस्य शिल्पिनः कार्यश्रद्धां दृष्ट्वा नितराम् आश्चर्यान्वितः अभवत्।